श्रीकृष्णपरब्रह्मणे नमः। अथ अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक् केशिनि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्याग्यं विचक्षणाः त्याजं दोषवदित्येक्ते कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याज्यमिति च परे निश्चयं शृणु मे तत्र त्यागे भर्त सत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमं। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्याग तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात्वजेत् सकृत्य राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमिच्छेव यत्कर्म नियम्त क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागसात्विको मतः। सद्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्नसंशयः। न हि देहभृता शक्यं त्यक्तुं कर्माणा शेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः परं भवत्यत्यागिनां प्रेत्य न तु संन्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे। सांख्ये कृतान्ते प्रोक्तानि श्रद्धेये सर्वकर्मणाम् अधिष्ठानं तथा कर्म करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र सम्पञ्चमं। शरीरवाङ्मनोभिर्या कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तार महात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वा न स पश्यति दुर्मति। यस्य नाहं कृतो भावो बुद्धिर्यस न लिप्यते। हत्वापि स इमां लोकान् हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना। करणं कर्म कर्मेति त्रिविधः कर्मसङ्ग्रहः। ज्ञानकर्मं च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथा शृण्वतान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विधि सात्विकं। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं। यत्तु कृत्स्नवदेकस्य नाट्ये सक्तमहेतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतं। नियन्तं सङ्गरहित परागद्वेषतः कृतम् अफलप्रेपुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसा मनपेक्ष च पौरुषं मोहादारभ्यते कर्म
यत्तात्त नुप उच्यते। मुक्तसङ्गो नहं वादी जुतृत्साहसमन्वितः सिद्धसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः आयुक्तः प्राकृतः स्तब्धः शठो नैष्कृतिकोलसः निर्विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धमोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। मया धर्ममधर्मं च कार्यं च कार्यमेव च अयधावत् प्रजानाति बुद्धिः सा पार्थ राजसी। पार्थराजसी अधर्मं धर्माया मन्यते तपसा वृता सर्वार्थानां विपरीतांश्च बुद्धिः सा पार्थतामसी। धृत्वा मया धारयते मनस्प्राणेन्द्रिया क्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी। यमा स्वप्नं भयं शोकं विषादं मदमेव च न विमुचन्ति दुर्भेदा धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासा ध्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तदग्रे मृत्योपमं परिणामे विषमिव तत्सुखं संस्मृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्यं प्रमादोत्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविसां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रनैर्गुणैः समोदमां तपःशौचं कान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धो चाप्यपलायनं दानमे सर्वभावश्च क्षात्रं कर्म स्वभावजं कृषिगोरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। स्ये कर्मणभिरतः संसिद्धिः सब लभते नरः स्वकर्मनिरतसिद्धिं यथा विदन्ति तच्छृणु यथा प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। श्रेयान् स्वधर्मो विगुणः परधर्मात्यनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्
सर्वारम्भा हि दोषेण धूमेनाग्निरनावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथा प्रोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। बुद्धा विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषाव्युद्धस्य च विविक्तः सेवी लघ्वासी यतत्वाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममस्सान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्वा मामभिजानाति मावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञाते विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यापाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माण्यपि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः ततं भव मच्चित्त सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनक्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावज्ञेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि मनो यत् करिष्यन्स्यवसोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयान् सर्वभूतानि मन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसि शाश्वतम्। शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमुच्यैत दशेषेण यदेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे सरमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे नैष्यसि तत्त्वं ते प्रतिज्ञाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नातस्पस्काय न भक्ताय कदाचन स च शुश्रूषवे नावच्यं न च मां योऽभ्यसूयति एयमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिमयी परां कृत्वा मामेवैष्यत्य संशयः इति न च तस्मानुष्येषु कश्चिन्ने प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुविः अद्वेष्यते च य इमं धर्मं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धावान् न सूयश्च
शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयेकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय। अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा तत्प्रसादान्मयाच्युता स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममौ श्रौषम् अद्भुतं रोमहर्षणम्। व्यासप्रसादाच्छ्रुतवान् एतद्गुह्यमहं परं योगं योगीश्वरात् कृष्णात् साक्षात् कथय तस्मयं राजन् संसृत्य संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजान् हृष्यामि च पुनः पुनः यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूति ध्रुवा नीतिर्मतिर्मम। श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम 18 समाप्तः।